किमपि पुरुषार्थ प्रसविते स्वलावण्या शम सा द्रतदनुष महान्नयेत्रनवत् पुरः पुलुष्टम् दृशीता पुरमथन पुषीपायुधमपि यदि स्त्रैनम् देहे वीयम् न्यरत देहार्ध घटनात् अवैते त्वाम् आदावत वरद मुग्धा युवतया शिमशानेशा क्रीडा सुमृहर पिशः चः सचर चिता भस्मा लेहे पासृग पिनक रोटी परिकरः अमंगल्यम शीलं तव भवतु नहामेवमखिलं तथापि सुमरे त्रुहो नहं वरद परममे महंगलमसि मनः प्रत्यक् चिहिते सविदमव दाहायात् मरुता प्रहरिष्यत्रु महान प्रमद सले लोहोत्संचित दिशा यदा लोक्या लादं हृदय अवनिमह जामृतमये ददुत्यन्तस्तः त्वं किमपि यमिनस्तात् किल भवान् तमर्कस् त्वं सोहो महस्त्वमसि पवनः स्त्वं हुतवहस् त्वमापस्त्वं व्योमः त्वमुदरनिरात्मा त्वमिति च परिच्छिन्नाम् एवमे त्वयि परिणताम् बिभरतु गिरम् न विद्मस्तत्तः त्वं वयं यहतु यः त्वं न भवसि त्रीत्यसुरो व्रेति स्त्रुवनम् अथो त्रिने अपि सुरान् अकाराद्यै वरे नहि त्रिभिरभि दधतीर्न विकृति तुरीयं ते दाहाम् ध्वनिभिरनु संदानम् अनुभि समस्तु व्यस्तमेतां शरणदघ्नत्योमिति पदम् भवा शर्वो रुदिरा पशुपतिरथो ग्रासः महान् तथा भीमे शहानो इति यत् अभिधानः तकम् इदम् अमुष्म्यन् प्रीतिः कमे प्रविचर